स्वां गंधर्वा अघनं स्वामिन्द्रस्वां बृहस्पति स्वामोघदेवो मो राजा विद्वान् दत्त्वाधमुच्यत मृत्युञ्जयाय महारुद्राय साम्ब सदाशिवाय नमो नमः गन्धं स्वपरमयामि अलङ्करणार्दयाभरणार्दे अक्षतान् स्वपरमयामि ॐ मा भगवते महारुद्राय नमः त्रिदलं त्रिगुणाकारं त्रिजन्मपापसंहारम् एकविलवं शिवारमणम् महारुद्राय नमो नमः माल्यादीनि सुगन्धेनि पुष्पाणि महारुद्रदेवताभ्यो नमो नमः नमस्कारान् समर्पयामि ॐ मा धरं पुरः पितरं च प्रयन् स्वः भगवती गौर्यै नमो नमः निश्चितराय द्वा पार्वतीनै ॐ जयन्ती मङ्गलाकाली भद्रकाली कपालिनी दुर्गा समाधिवाधारिणी त्रिगुणात्मिकायै दुर्गा देवतायै नमो नमः नमस्कारान् समर्पयामि ॐ नमो देव्यै महादेव्यै शिवाय नमस्कारान् समर्पयामि अनजरि ચંદન કરે પૂજા છે ને યાર ત્રંબકમ તમને આવડે છે બોલો ને તો પછી પાછી લાગે બોલવા મારો હેડો એક ચમકી પાણી બોલ્યું सुगन्धिं पुष्टिवर्धनं वाहकमिव बन्धनां मृत्युर्मुखीयमामृतात् ક્રેન છે ને હા એ ચોખા વધારી દો ક્રેન ઉપર વધારી દો હા યંત્ર રાજા વિદમહે મહાયંત્રાય ધીમહે તન્નો યંત્ર પ્રચોદયાત कटाह संभ्रम भ्रमिलिंप निर्जरी विलोल वीचि वल्लरी विराजमान मूर्धनी ललाट पट्ट पावके किशोर चंद्र शेखरे रति प्रतीक्षण छाया उसकी भुजाएं बदले कथाएं भागीरथी तेरी तरफ शिव जी चले देख जरा ये विचित्र माया आदि
Amen.
स्मरणेन यक्षा स्मरणेन